ॐ श्रीमात्रे नमः श्रीमहालक्ष्मी अष्टोत्तरशतनामावळी ॐ प्रकृत्यै नमः ॐ विकृत्यै नमः ॐ विद्यायै नमः ॐ सर्वभूतहितप्रदायै नमः ॐ श्रद्धायै नमः ॐ विभुत्यै नमः सुरभ्यै नमः ॐ परमात्मिकायै नमः ॐ वाचे नमः ॐ पद्मालयायै नमः ॐ पद्मायै नमः ॐ शुचये नमः ॐ स्वाहायै नमः ॐ स्वधायै नमः सुधायै नमः ॐ धन्यायै नमः ॐ हिरण्मयै नमः ॐ लक्ष्म्यै नमः ॐ नित्यपुष्टायै नमः ॐ विभावर्यै नमः ॐ अदित्यै नमः ॐ दै नमः ॐ दीप्तायै नमः ॐ वसुधायै नमः ॐ वसुधारिण्यै नमः ॐ कमलायै नमः ॐ कान्ताय नमः ॐ कामाक्ष्यै नमः ॐ क्षीरोदसम्भवायै नमः ॐ अनुग्रहपरायै नमः ॐ बुद्धये नमः ॐ अनघायै नमः ॐ हरिवल्लभायै नमः ॐ अशोकायै नमः ॐ अमृतायै नमः ॐ दीप्तायै नमः ॐ लोकशोकविनाशिन्यै नमः ॐ धर्मनिलयायै नमः ॐ करुणाय नमः ॐ लोकमात्रे नमः ॐ पद्मप्रियाय नमः ॐ पद्महस्ताय नमः ॐ पद्माक्षै नमः पद्मसुन्दर्यै नमः ॐ पद्मोद्भवायै नमः ॐ पद्ममुख्यै नमः ॐ पद्मनाभप्रियायै नमः ॐ रमायै नमः ॐ पद्ममालाधराय नमः ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ पद्मगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ सुप्रसन्नायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रवदनायै नमः चन्द्रायै नमः ॐ चन्द्रसहर्यै नमः ॐ चतुर्भुजायै नमः ॐ चन्द्ररूपायै नमः ॐ इन्दिरायै नमः ॐ इन्दुशीतलायै नमः ॐ आह्लादजनन्यै नमः ॐ पुष्ट्यै नमः शिवायै नमः ॐ शिवकर्यै नमः ॐ सत्यै नमः ॐ विमलायै नमः ॐ विश्वजनन्यै नमः ॐ तुष्टये नमः ॐ दिद्र्यनाशिन्यै नमः ॐ प्रीतिपुष्करिण्यै नमः शान्तायै नमः ॐ शुक्लमाल्याम्बराय नमः ॐ श्रियै नमः ॐ भास्कर्यै नमः ॐ बिल्वनिलयायै नमः ॐ वरारोहायै नमः ॐ यशस्विन्यै नमः ॐ वसुन्धराय नमः उदाराङ्गाय नमः ॐ हरिण्यै नमः ॐ हेममालिन्यै नमः ॐ धनधान्यकर्यै नमः ॐ सिद्धये नमः ॐ सदा सौम्याय नमः ॐ शुभप्रदायै नमः ॐ नृपवेश्मगताय नमः नन्दायै नमः ॐ वरलक्ष्म्यै नमः ॐ वसुप्रदायै नमः ॐ शुभायै नमः ॐ हिरण्यप्राकारायै नमः ॐ समुद्रतनयायै नमः ॐ जयायै नमः ॐ मङ्गलाय देव्यै नमः विष्णुवक्षस्थलस्थिताय नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः ॐ नारायणसमाश्रितायै नमः ॐ दारिद्रध्वंसिन्यै नमः ॐ सर्वोपद्रववारिण्यै नमः ॐ नवदुर्गायै नमः महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नाय नमः ॐ भुवनेश्वर्यै नमः इति श्रीलक्ष्म्याष्टोत्तरशतनामावलिः सम्पूर्णम् ॐ श्री, श्री नमः శ్రీ మాతృతీ నమ లక్ష్మీదేవ్యై నమ లక్ష్మీదేవ్యై నమ లక్ష్మీదేవ్యై నమ నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి ఓం శ్రీ మహాలక్ష్మీదేవి మహాని కామెంట్ చేయండి మరిన్ని స్తోత్రాలు మంత్రాల కోసం నా ఛానల్ని వీక్షించండి